विदेशमन्त्री एस जयशङ्करः कनाडा ब्रिटेन देशयोः विदेशमन्त्रिभ्यां सह वार्तां कृतवान्। अफगानिस्तानस्य वर्तमानस्थितौ चर्चा, स्वीय ईरानी ओमान समकक्षाभ्यां सह अपि चर्चा कृता। विदेशमन्त्री एस जयशङ्करः अद्य स्लोवेनिया, क्रोएशिया, डेन्मार्क इति देशत्रयस्य चतुर्दिवसीययात्रायां गमिष्यति। स्लोवेनियायाम् असौ तत्रत्य विदेशमन्त्री आञ्जे लोगर इत्यनेन साकं संवादम् आचरिष्यति। सः स्लोवेनिया अपि च क्रोएशिया, डेन्मार्क इति देशत्रयस्य चतुर्दिवसीययात्रायां भविष्यति। अफगानिस्ताने तालिबान प्रशासनस्थापनस्य प्रक्रिया आरब्धा। यूरोपीयसङ्घः इस्लाम आतङ्कवादिनां समूहम् अफगानिस्तानस्य नूतनशासकरूपेण मान्यताप्रदाने शीघ्रता न करिष्यति। अफगानिस्तानां पुनर्वासस्य कृते वित्तपोषणं सुरक्षयितुं योजना। टोक्यो पैरालम्पिक क्रीडायाम् अद्य भारतीय क्रीडकाः अनेकासु प्रतिस्पर्धासु भागं ग्रहीष्यन्ति। पुरुषाणां शॉटपुट क्रीडायाम् अरविन्द मलिकतः स्वर्णपदकस्य अपेक्षा अस्ति। भारतीय क्रीडकाः अद्य लक्ष्यभेदस्पर्धायां कैनो स्प्रिंट, ताइक्वांडो स्पर्धासु भागं ग्रहीष्यन्ति। भारत इंग्लैंडयोर्मध्ये पञ्चनिकषस्पर्धा श्रृङ्खलायाः चतुर्था निकषस्पर्धा अद्य कैनिङ्ग्टन् ओवल् इत्यस्मिन् क्रीडाङ्गणे क्रीडिष्यते। भारतम् अस्यां स्पर्धा श्रृङ्खलायां विजित्य स्पर्धायाम् अग्रत्वं स्वीकरिष्यति इति आशास्यते। अभिवादे, अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतं डीडी न्यूज़ वार्ताप्रसारणे। विदेशमन्त्री एस जयशङ्करः अफगानिस्तानस्य सङ्कटमालक्ष्य स्वीयेन ईरानी समकक्षेण हुसैन अमीर अब्दुल्लाहियान् इत्यनेन साकं सह वार्ताम् अकरोत्। अफगानिस्तानस्य स्थित्या सहैव द्विपाक्षिकविषयेषु अपि चर्चां कृतवान्। विदेशमन्त्री कनाडा देशस्य विदेशमन्त्रिणा मार्क गार्न्यू इत्यनेन साकं दूरवाण्या वार्तां कृतवान्। इतः प्राक् असौ ब्रिटेन देशस्य विदेशमन्त्री डोमिनिक रॉब अपि च ओमानस्य विदेशमन्त्रिणा सह अपि वार्तां कृतवान्। अपि च उभौ अफगानिस्तान विषये विचारविमर्शं कृतवन्तौ। विदेशमन्त्री एस जयशङ्करेण बुधवासरे ब्रिटेनस्य विदेशमन्त्री डोमिनिक रॉब इत्यनेन साकं द्वितीयवारम् अफगानिस्तानस्य वर्तमानस्थितिमालक्ष्य वार्ता कृता। स्वीय ट्वीटमाध्यमेन तेनोक्तं यत् ब्रिटेनस्य विदेशमन्त्री डोमिनिक रॉब इत्यनेन साकं पुनः वार्तां कृत्वा आनन्दम् अनुभवामि। वार्ता अफगानिस्तान संबंधी घटनाक्रमे केन्द्रिता आसीत्। विदेशमन्त्री एस जयशङ्करः अद्य स्लोवेनिया, क्रोएशिया, डेन्मार्क इति देशत्रयस्य चतुर्दिवसीययात्रायां गमिष्यति। स्लोवेनियायाम् असौ तत्रत्य विदेशमन्त्री आञ्जे लोगर इत्यनेन साकं संवादम् आचरिष्यति। अवधेयास्पदमस्ति यत् स्लोवेनिया राष्ट्रं विदेशमन्त्रिणं डॉक्टर एस जयशङ्करं यूरोपीय संघस्य सदस्यदेशानां विदेशमन्त्रिणाम् अनौपचारिक उपवेशने भागग्रहणाय आमन्त्रयत् अस्ति। असौ यूरोपीय संघस्य सदस्यदेशानां विदेशमन्त्रिभिः साकं चर्चां करिष्यति। शुक्रवासरे विदेशमन्त्री क्रोएशिया राष्ट्रस्य विदेशमन्त्री गॉर्डन ग्रिलिक रेडमैन इत्यनेन साकं वार्तां करिष्यति। सितंबर मासस्य चतुर्थे पंचमे च दिवसे विदेशमन्त्री डेन्मार्क देशे भारत डैनिश संयुक्त आयोगस्य चतुर्थोपवेशनस्य सह अध्यक्षतां करिष्यति। अमेरिका देशस्य रक्षामन्त्री लॉयड ऑस्टिनः उक्तवान् यत् अमेरिका देशेन अफगानिस्तानात् प्रायः 6,000 अमेरिकीय नागरिकाः निष्कासिताः। आहत्य 1,24,000 जनाः आनीताः। ऑस्टिनः उक्तवान् यत् सः गर्वमनुभवति यत् कथम् अनेकाः सैन्यसदस्याः अफगान शरणार्थिनां स्वागतं कृतवन्तः। सः उक्तवान् अमेरिका स्वीय इतिहासे नागरिकाणां बृहत्तमं निष्कासनकार्यं कृतवान्। अमेरिकादेशः तान् जनान् अपि सम्मानयति ये अफगानिस्ताने युद्धसमये मृताः, अपि च ते अग्रिमसप्ताहे उपत्यकायाः निरीक्षणं करिष्यन्ति इति। I would not want to make any predictions. I would tell you that we're going to do everything that we can
to make sure we remain focused on ISIS-K, understand that network, and at the time of our choosing in the future, hold them accountable for what they've done. यूरोपीयसङ्घस्य कथनमस्ति यत् तालिबानेन सह सम्पर्कस्य आवश्यकता भविष्यति, परन्तु औपचारिकरूपेण इस्लाम आतङ्कवादिनां समूहम् अफगानिस्तानस्य नूतनशासकरूपेण मान्यताप्रदाने शीघ्रता न करिष्यति। एशिया प्रशान्तक्षेत्रयोः कृते यूरोपीय आयोगस्य प्रबन्धनिदेशकः उक्तवान् यत् यूरोपीयसङ्घस्य योजना प्रायः 63,000 अफगानस्थानां पुनर्वासस्य मार्गं प्रशस्तयितुं 30 मिलियन् यूरो इति वित्तपोषणं सुरक्षितकरणस्य अस्ति। कोरोना इति वैश्विकसङ्क्रमणम् उन्मूलयितुं सूच्यौषधप्रयोगाभियाने भारतं जवीयस्य गत्या समेधते। केन्द्रीयस्वास्थ्यपरिवारकल्याणमन्त्रालयेन कथितं यत् राष्ट्रव्यापी सूच्यौषधप्रयोगाभियानान्तर्गतं देशे साम्प्रतं यावत् 17.67 कोटि कोरोना प्रतिरोधि सूच्यौषधानि जनेभ्यः प्रदत्तानि। ह्यः सायं 7 यावत् 42,000 लक्षानि सूच्यौषधानि जनेभ्यः प्रदत्तानि। सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः ह्यः प्रथम ब्रिक्स चलचित्र प्रौद्योगिकी गोष्ठ्याः उद्घाटनं कृतवान्। स्वीय आभासीय संबोधने अनुराग ठाकुरः उक्तवान् यत् एषा संगोष्ठी अस्मिन् वर्षे भारते ब्रिक्स शिखर सम्मेलनात् पूर्वं ये विशेषायोजनानि भवन्ति तस्य एव अंशः अस्ति। India takes pride in organizing the first ever BRICS Film Technology Symposium as a part of the special events planned in run-up to BRICS Summit to be held in India. As you all know, India is preparing to host the 13th BRICS Summit this year. During the chairmanship of India, we aim to promote institution building to further deepen, sustain and institutionalize BRICS cooperation. सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः उक्तवान् यत् सदस्यदेशानां मध्ये सम्बन्धान् सुदृढीकरणाय भारतं महत्त्वपूर्णां भूमिकां निभालयिष्यति। श्री ठाकुरः उक्तवान् यत् एषा गोष्ठी सर्वेषां सदस्यदेशानां जनाः एकत्र आगच्छेयुः अस्यां दिशि एकः पदक्षेपः अस्ति। India is a pivotal power in Asia today, and as a member of the BRICS consortium, we would like to play a crucial role to strengthen ties between the member countries. And organizing the BRICS Film Technology Symposium is a step in the direction to bring the people from all member states together. प्रधानमंत्री नरेंद्र मोदी ह्यः श्रील भक्तिवेदांत स्वामी प्रभुपाद इत्यस्य 25तमीं जयन्तीम् आलक्ष्य आभासीय माध्यमेन स्मृतिचिह्नरूपेण 125 रूप्यकस्य एकं नाणकं लोकाय समर्पितवान्। समारोहं सम्बोधयन् श्री मोदी कथितवान् यत् स्वामी प्रभुपाद न केवलं भगवतः श्रीकृष्णस्य महान् भक्तः आसीत् अपितु प्रख्यातः देशभक्तः अपि आसीत्। हम सब जानते हैं कि प्रभुपाद स्वामी एक अलौकिक कृष्ण भक्त तो थे ही, साथ ही वो एक महान भारत भक्त भी थे। उन्होंने देश के स्वतंत्रता संग्राम में संघर्ष किया था। उन्होंने असहयोग आंदोलन के समर्थन में स्कॉटिश कॉलेज से अपना डिप्लोमा तक लेने से मना कर दिया था। प्रधानमंत्री नरेंद्र मोदी उक्तवान् यत् भारतस्य योगज्ञानम् अत्रत्य स्थायी जीवनशैली तथा च आयुर्वेद सदृशं विज्ञानम् अशेषे अपि विश्वे प्रसृतः अस्ति। भारत दुनिया को कितना कुछ दे सकता है, आज इसका एक बहुत बड़ा उदाहरण है विश्व भर में फैला हुआ हमारा योग का ज्ञान, हमारी योग की परंपरा, भारत की जो सस्टेनेबल लाइफस्टाइल है, आयुर्वेद जैसे जो विज्ञान है। हमारा संकल्प है कि इसका लाभ पूरी दुनिया को मिले। श्री मोदी इस्कॉन इति संस्थायाः प्रशंसामपि कृतवान्। उक्तवान् च इस्कॉन समग्र विश्वाय ज्ञानं दत्तवत् यत् भारताय आस्थायाः अर्थः अस्ति
उत्साहः उल्लासः मानवतायाम् आस्था च। हम जब भी किसी दूसरे देश में जाते हैं और वहां जब लोग हरे कृष्ण बोलकर मिलते हैं तो हमें कितना अपनापन लगता है, कितना गौरव भी होता है। कल्पना करिए, यही अपनापन जब हमें मेक इन इंडिया प्रोडक्ट के लिए मिलेगा तो हमें कैसा लगेगा। स्वामी प्रभुपाद इस्कॉन इति संस्थायाः स्थापनां कृतवान्, यत् हि हरे कृष्ण आन्दोलनरूपेण ज्ञायते। इस्कॉन संस्था द्वारा श्रीमद्भगवद्गीतायाः अन्यवैदिकसाहित्यस्य च 89 भाषासु अनुवादं कृत्वा सम्पूर्णे विश्वे वैदिकसाहित्यस्य प्रचारप्रसाराय महत्त्वपूर्णभूमिका निभालिता। स्वामिना शताधिकानि मन्दिराणि स्थापितानि, अथ च विश्वाय भक्तियोगस्य मार्गे अनुसरणाय शिक्षां प्रदातुम् अनेकानि पुस्तकानि अपि लिखितानि। आयुषमन्त्रालयेन कार्यस्थले योगस्य वर्धनाय ह्यः योगा ब्रेक इति चरिष्णुतन्त्रस्य शुभारम्भं कृतम्। 5 निमेषस्य योग ब्रेक प्रोटोकाल् इत्येतत् मानसिक कष्टादिकं दूरीकरणाय नवस्फूर्तिः आनेतुं, कार्यस्थले व्यक्ते कार्यक्षमतां च सुदृढीकर्तुं, कार्ये विशेष अवधानं दातुम् इत्येतत् सम्मिलितमस्ति। योग ब्रेक इति चरिष्णुतन्त्रस्य शुभारम्भं केन्द्रीय आयुषमन्त्री सर्बानन्द सोनोवालः कृतवान्। अस्मिन् अवसरे प्रधानमन्त्री कार्यालये राज्यमन्त्री जितेन्द्र सिंहः, विधिमन्त्री किरेन रिजिजूः, विदेशराज्यमन्त्री मीनाक्षी लेखी अपि उपस्थिताः आसन्। आयुषमन्त्री सर्बानन्द सोनोवालः उक्तवान् यत् कार्यस्थले जनानां स्वास्थ्यविषये इतोपि परिष्कारः भविष्यति। Yoga break, a yoga protocol consists of a very few useful yoga practices devised to de-stress, refresh and refocus on work to increase the productivity of individuals at workplace. The concept of yoga break is relevant to working professionals all over the world. केन्द्रीय विधिमन्त्री किरेन रिजिजूः उक्तवान् यत् सामान्यजीवने मेलयितुम् उत्तमः पदक्षेपः अस्ति, एवं च योगः सर्वेषां कृते लाभप्रदः अस्ति। वाई ब्रेक जो करा रहे हैं, योगा ब्रेक का जो ऐप आज लॉन्च हो रहा है, ये मुझे ऐसा लगता है कि ये तो आग की तरफ फैलेगा और सब इसको एडॉप्ट करेगा। कोई ऑफिस जाता है, कोई घर में काम करता है या किसी न किसी रूप से लोग बिजी होते हैं, तो ये बहुत ही साधारण तरीका है कि कहीं भी रहे आप इसको कर सकते हैं। टोक्यो पैरालम्पिक क्रीडायाम् अद्य भारतीयक्रीडकाः अनेकासु प्रतिस्पर्धासु भागं ग्रहीष्यन्ति। पुरुषाणां शॉट्पुट् क्रीडायाम् अरविन्द मलिकतः स्वर्णपदकस्य अपेक्षा अस्ति। एतदतिरिक्तं बैडमिण्टन् स्पर्धायामपि स्वीयप्रदर्शनं क्रीडकाः अद्य करिष्यन्ति। अरविन्दः शॉट्पुट् F35 इत्यस्य उपान्त्यचक्रे सायं 13:04 दर्शयिष्यति। एतदतिरिक्तं लक्ष्यभेदस्पर्धायां कैनो स्प्रिंट ताइक्वांडो स्पर्धासु भारतीयक्रीडकाः भागं ग्रहीष्यन्ति। भारत इंग्लैंड देशयोर्मध्ये पञ्चनिकषस्पर्धा श्रृङ्खलायाः चतुर्था निकषस्पर्धा अद्य कैनिङ्ग्टन् ओवल् इत्यस्मिन् क्रीडाङ्गणे क्रीडिष्यते। भारतीयदलस्य कैनिङ्ग्टन् ओवल् इत्यस्मिन् क्रीडाङ्गणे प्रदर्शनं साम्प्रतं यावत् सम्यक् न अभवत्। दलमस्मिन् क्रीडाङ्गणे स्वीयं गतद्वन्द्वं 18-2000 क्रीडितवत्, यस्मिन् दलं पराजयं सम्मुखीकृतवत्। अस्यां चतुर्थनिकषस्पर्धायां दलं भव्यं प्रदर्शनं कुर्यात् इति आशा अस्ति। अवधेयास्पदमस्ति यत् पञ्चक्रीडा निकषस्पर्धाशृङ्खलायाम् अस्यां भारतम् 1-1 अङ्केन अग्रत्वं भजते। गतस्पर्धा इंग्लैण्डदेशेन विजिता आसीत्, अतः भारतम् अस्यां स्पर्धाशृङ्खलायां विजित्य स्पर्धायाम् अग्रत्वं स्वीकरिष्यति इति आशास्यते। वार्तासंस्करणमेतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।